नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं चंपूकाव्यस्य षष्ठभागस्य विषये आलोचनां कुर्मः। एतस्य षष्ठभागस्य विषयस्य नाम भवति चंपूरामायणं भोजदेवाः। तर्हि अयान्तु विषयारम्भं कुर्मः। चंपूरामायणम् एकं चंपूकाव्यं भवति। चंपूरामायणस्य कर्ता भोजदेवः अस्ति। भोजदेवस्य समयः 1062 तः 1111 विक्रमाब्दमभितः आसीत्। भोजदेवः परमारवंशे जनीं लब्धवान्। भोजदेवः धारानगर्यां राजा आसीत्। धारानगर्याः वर्तमाननाम धारवाड़ इति भवति। विदर्भ इति स्थानं सम्प्रति कर्णाटके राज्ये वर्तते। विदर्भराजाः भोजराजाः अथवा भोजदेवाः भवति। चंपूरामायणस्य प्रतीकाण्डपुष्पिकायाम् अयं विषयः उल्लिखितः अस्ति यत् इति श्री विदर्भराज विरचिते चंपूरामायणे इत्युल्लेखः वर्तते। चंपूरामायणं भोजदेवः रचितवान् इति चंपूरामायणे युद्धकाण्डे इदं वाक्यम् उल्लिखितं वर्तते यथा इति विदर्भराज विरचिते चंपूरामायणे। चंपूरामायणं भोजदेवः रचितवान् इतोपि एकं वाक्यं तत्रैव विद्यते यथा भोजेन तेन रचितमिति पूरयिष्यत्। युद्धकाण्डे इदं वाक्यं वर्तते। चंपूरामायणस्य युद्धकाण्डस्य रचनां लक्ष्मणभट्टः अकरोत्। विदर्भदेशे ये राजानः अभवन् तेषां राज्ञाम् उपाधिः भोजः इति आसीत्। भोजप्रबन्धग्रन्थस्य ग्रन्थकारः बल्लालसेनः भोजराजं विद्वद्मूर्धन्यः भोजः इति अकथयत्। रघुवंशे कालिदासः भोजराजविषये इत्थम् अवदत् यथा भोजेन दूतो रघवे विसृष्टः। पंचम सर्गः। भोजराजः सिन्धुराजस्य पुत्रः आसीत्। चंपूरामायणस्य आरम्भात् पंचम सर्गं यावत् भोजराजः अरचयत्। इत्युक्ते पंचम काण्डं यावत् भोजराजः अरचयत्। भोजप्रणीतस्य चंपूरामायणस्य युद्धकाण्डस्य रचनां लक्ष्मणभट्टः एव अकरोत्। चंपूरामायणस्य उत्तरकाण्डस्य रचनां वेङ्कटराजः अकरोत्। चंपूरामायणे सप्तकाण्डानि सन्ति।
चम्पूरामायणे यानि सप्तकाण्डानि सन्ति तेषां काण्डानां नामानि इत्थं भवन्ति यथा बालकाण्ड, अयोध्याकाण्ड, आरण्यकाण्ड, किष्किन्धाकाण्ड, सुन्दरकाण्ड, युद्धकाण्ड, उत्तरकाण्ड इति। चम्पूरामायणे प्रधाना रीति वैदर्भी भवति। चम्पूरामायणे उपमानुप्रासयोः द्वयोः अलङ्कारयोः वैचित्र्यं नितरां वर्तते। चम्पूरामायणस्य उपमानुप्रासालङ्कारयोः वैचित्र्यं जानकीहरणे कुमारदास कविः स्मरति। चम्पूरामायणे कैशिकी वृत्तिः त्यक्ता अस्ति। चम्पूरामायणे या कथा अस्ति सा कथा पावना पवित्रा भवति। चम्पूरामायणे नायकः श्रीरामः भवति। चम्पूरामायणे नायिका सीता भवति। चम्पूरामायणे अंगीरसः इत्युक्ते प्रधानरसः करुणरसः भवति। करुणरसस्य स्थायीभावः शोकः अस्ति। चम्पूरामायणस्य खलनायकः रावणः भवति। चम्पूरामायणे चम्पूविषये भोजदेवः इत्थम् अवदत् यथा गद्यानुबन्धरसमिश्रितपद्यसूक्ति हृद्या हि वाद्यकलया कलितेव गीतिः तस्माद्दधातु कविमार्गजुषां सुखाय चम्पूप्रबन्धरचनां रसनामदीया। चम्पूरामायण 1-3। चम्पूरामायणस्य मङ्गलपद्यम् इत्थं भवति यथा लक्ष्मीं तनोतु नितरामितरानपेक्ष्य मङ्घ्रिद्वयं निगमसाक्षिशिखाप्रवालं हेरम्बमम्बुरुहडम्बरुचौर्यनिघ्नं विघ्नात्रिभेदशतधारधुरं धरं नः। भोजराजः स्वजीवने एतान् सर्वान् ग्रन्थान् अरचयत्। ते च ग्रन्थाः इत्थं भवन्ति यथा नंबर 1 आदित्यप्रतापसिद्धान्तः ज्योतिषग्रन्थः। नंबर 2 राजमार्तण्डः ज्योतिषग्रन्थः। नंबर 3 राजमृगाङ्कः ज्योतिषग्रन्थः। नंबर 4 विद्वज्जनवल्लभः ज्योतिषग्रन्थः। नंबर 5 आयुर्वेद सर्वस्व वैद्यक ग्रन्थः। नंबर 6 विश्रांत विद्या विनोदाः वैद्यक ग्रन्थः। नंबर 7 चाणक्य नीतिः नीतिशास्त्र ग्रन्थः। नंबर 8 नाममालिका कोश ग्रन्थः। नंबर 9 तत्व प्रकाशः शैव दर्शन ग्रन्थः। नंबर 10 शिव तत्वमालिका शैव दर्शन ग्रन्थः। नंबर 11 युक्ति कल्पतरुः शैव दर्शन ग्रन्थः। नंबर 12 सिद्धांत संग्रहः शैव दर्शन ग्रन्थः। नंबर 13 राजमार्तण्डः पातंजल योग दर्शन ग्रन्थः। नंबर 14 व्यवहार समुच्चयः धर्मशास्त्र ग्रन्थः। नंबर 15 चारुचर्या धर्मशास्त्र ग्रन्थः। नंबर 16 शालिहोत्रम
अश्ववैद्यक ग्रंथाः नंबर 17 शब्दानुशासनम व्याकरण ग्रंथाः नंबर 18 समरांगण सूत्रधाराः शिल्पशास्त्र ग्रंथाः नंबर 19 सुभाषित प्रबंधाः सुभाषित ग्रंथाः नंबर 20 सरस्वती कंठाभरणम अलंकार ग्रंथाः नंबर 21 चंपू रामायणम चंपू ग्रंथाः भोजराजस्य या वंशावली आसीत् सा च वंशावली इत्थं भवति। अतः आरंभात् अंतं यावत् तस्य भोजराजस्य वंशावली विषये अहं वदामि। नंबर 1 उपेन्द्राः नंबर 2 वैरिसिंहाः नंबर 3 सीयकाः नंबर 4 वाक्पतिः नंबर 5 वैरिसिंहः द्वितीयाः नंबर 6 सीयकाः द्वितीयाः नंबर 7 वाक्पतिः मुञ्जाः द्वितीयाः नंबर 8 सिन्धुलाः नंबर 9 भोजराजाः। एवं रूपेण भोजराजस्य वंशे 9 राजानः आसन्। तेषां राज्ञां विषये उक्तवान्। अतः अद्य एतावत् पर्यन्तं चंपू ग्रंथस्य विषये वयम् आलोचनां कृतवन्तः। श्वः सप्तम भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।